पुस्तकालय भक्ति शाश्वत प्रेम कला आमुख प्रेम्णः एकः शब्दः अस्ति यस्य वयम् अधिकतया प्रयुञ्ज्महे न्यूनतया च अवगच्छामः। समस्या अस्ति यत् प्रेम्णः अनेकाः प्रकाराः सन्ति। विभिन्न प्रकारस्य प्रेम्णः मध्ये वयं यत् भेदं कर्तुं शक्नुमः तस्य एकः सम्बन्धः कालेन अवधिना सह अस्ति। प्रेम कियत् कालं यावत् स्थास्यति। केचन प्रेम कतिपयदिनानि, केचन जीवनं, केचन च सदा स्थास्यन्ति। अधिकांशः प्रेम्णः उत्तरस्य आकाङ्क्षां कुर्वन्ति, परन्तु व्यर्थम्। शरीरान्तरे प्रेम क्षणिकं भवितव्यं नित्यैकान्ताना शरीरं क्षणिकं भवति। किन्तु आत्मानं किम्? एकान्ताः शाश्वते आध्यात्मिकलोके न मिलन्ति तत्र च अमृतप्रेम न भोक्ष्यन्ति कदाचित्। परन्तु प्रश्नः अस्ति यत् वयम् आध्यात्मिकजगत् कथं प्राप्नुमः तदर्थं विशेषप्रकारस्य प्रेमस्य आवश्यकता वर्तते। व्यक्तिगतात्मनः परमात्मनः ईश्वरस्य च प्रेम। वस्तुतः वयम् अस्थायी असन्तोषजनक प्रेम सम्बन्धजाले गृहीताः स्मः यतोहि वयम् ईश्वरं कथं प्रेम्णमः इति विस्मृतवन्तः। अतः व्यक्तिगतात्मनः परमात्मनः च मध्ये आध्यात्मिकः प्रेम्णः सर्वाधिकः महत्त्वपूर्णः प्रकारः प्रेम अस्ति। एकमात्रं प्रेम यत् यथार्थतया शाश्वतम् अस्ति। वस्तुतः वयं यत् अन्यत् किमपि प्रकारस्य प्रेम अनुभवामः तत् व्यक्तिगतात्मनः परमात्मनः च मूलप्रेमविनिमयस्य प्रतिबिम्बः भवति। अयं विशेषः प्रेम्णः संस्कृतिभक्तिः इति उच्यते। तस्य च प्रेमस्य प्रबोधनप्रक्रिया भक्तियोगः शाश्वत प्रेमकला इति कथ्यते। भक्तिः त्रयः विषयाः अन्तर्भवन्ति कान्तः, प्रियः, प्रेमसम्बन्धः च। भक्त्याः त्रयः अपि नित्याः। प्रेमी व्यक्तिगत आत्मा, शाश्वतः, प्रियः परमात्मा नित्यः, प्रेमसम्बन्धश्च भक्तिश्च शाश्वतः। षोडशशतके श्रीलरूप गोस्वामिनाम्ना भक्तियोगस्य अत्यन्तं उन्नतेन तस्य सिद्धान्ताभ्यासस्य च हस्तपुस्तिका लिखिता। भक्तिरसामृत सिन्धु इति पुस्तकं दिव्या प्रेमामृत सागरः इति आहूतवान्। चिरकालं यावत् तस्य रहस्यानि प्राचीन संस्कृत भाषायां निरुद्धानि आसन्। अस्माकं सौभाग्येन भक्तियोगस्य ज्ञानस्य युक्तिना च आधुनिकः स्वामी हिज दिव्या कृपा श्रीलाय श्रील प्रभुपादः तस्य अनुवादस्य शीर्षकं भक्ति अमृतम् अकरोत्। प्रेम स्वस्य भौतिक प्रकटीकरणे प्रायः स्थानाय सह सम्बद्धं भवति। वसन्तकाले पेरिस् इत्यादीन् गरम् अथवा समुद्रतटे यत्र प्रेम सह गच्छति स्म तथैव आध्यात्मिकप्रेमस्यापि स्थानाय सह सम्बद्धः भवति। एतादृशं सर्वोच्चं स्थानं वृन्दावनम् अस्ति यत् शाश्वतस्य आध्यात्मिकस्य स्थानस्य पार्थिवं प्रकटीकरणम् अस्ति यत्र ईश्वरः आध्यात्मिक आकाशे स्वस्य नित्यसहचरैः सह प्रेम्णा लीलामानन्दयति। वृन्दावने अनेकानि मन्दिराणि सन्ति। तेषु एकं राधादामोदरमन्दिरं रूप गोस्वामिना सह सदा सम्बद्धं यतः तस्य भौतिकरूपं तत्र वन्तेष्टितम् अस्ति। मन्दिरस्य एकस्मिन् प्राङ्गणे तस्य लघु स्मारकं समाधिः इति उत्तिष्ठति। 1965 तमे वर्षे अमेरिकादेशम् आगमनात् पूर्वं श्रीलप्रभुपादः राधादामोदरमन्दिरस्य शान्तकक्षे निवसति स्म। तस्य खिड़क्याः माध्यमेन रूप गोस्वामिस्य समाधिं दृष्ट्वा प्रेरणाम् आकर्षयति स्म। 7 वर्षेभ्यः अनन्तरं श्रीलप्रभुपादः राधादामोदरमन्दिरं प्रत्यागतवान्। प्राङ्गणे च रूप गोस्वामी समाधिसमीपे शिष्याणां कृते भक्ति अमृतस्य विषये व्याख्यानमालाम् यच्छत्। भक्तिविषये गहनाध्यात्मिकदृष्टिकोणेन परिपूर्णाः तेभ्यः व्याख्यानेभ्यः चयनाः पुस्तकस्य द्रव्यं निर्मातुम् अनेकरापि डिवोशन् इत्यस्य विषये सह संलग्नाः सन्ति। रूप गोस्वामिस्य भक्तियोगस्य शाश्वत प्रेम कला विषये उपदेशेषु भागं गृहीत्वा आमन्त्रयामि यथा तस्य अग्रणी आधुनिकानुयायिनः शिष्यक्रमेण अस्माकं समीपम् अवतरन्ति। यदि वयं भक्तियोगद्वारा ईश्वरं प्रेम्णा शिक्षितुं शक्नुमः तर्हि सर्वस्य च समुचितरीत्या प्रेम कर्तुं शिक्षितुं शक्नुमः। यथा अस्मान् सर्वाधिकं सुखम् उत्तमं सुखं शाश्वत प्रेमस्य सुखं च आनिष्यति।
संपादकाः भक्ति अमृतं किम्। भक्ति अमृतं श्रीरूप गोस्वामी प्रभुपादेन संस्कृतेन लिखितस्य भक्तिरसामृत सिंधुस्य सारांश अध्ययनम् अस्ति। चैतन्य महाप्रभुस्य प्रत्यक्ष शिष्याणां षट् गोस्वामिना प्रमुख्य यदा प्रथमवारं चैतन्येन सह मिलितवान् तदा श्रीरूप गोस्वामी प्रभुपादः भारतस्य बङ्गालस्य मुस्लिं सर्वकार्यमन्त्रीरूपेण नियोजितः आसीत्। ततः सः तस्य भ्राता सनातनः च क्रमशः दबिराखासा साकार मल्लिका इति नामाङ्किताः। ते च नवाब हुसैन शाहस्य मन्त्रीरूपेण उत्तरदायित्वं धारयन्ति स्म। तस्मिन् समये 65 वर्षपूर्वं हिन्दुसमाजः अतीव कठोरः आसीत्। यदि ब्राह्मण जातेः सदस्यः मुस्लिं शासकस्य अधीनं सेवाब्दं स्वीकुर्वति स्म तर्हि सः सदैव ब्राह्मणसमाजात् निराकृतः भवति स्म। तद्भ्रातृभ्यां विराखासा शक्रमल्लिका च ते उच्चस्थितस्य सरस्वत ब्राह्मणसमुदायस्य आसन्। परन्तु हुसैन शाहस्य सर्वकारे मन्त्रिपदं स्वीकृत्य तेषां बहिष्कारः अभवत्। चैतन्यस्य प्रसादः अस्ति यत् सः तौ उच्चव्यक्तिद्वयं स्वशिष्यत्वेन स्वीकृत्य ब्राह्मण संस्कृतेः उच्चतमं पदं गोस्वामीगणं प्रति उन्नतवान्। ततएव चैतन्यः हरिदासं क्यूर इत्यस्य शिष्यत्वेन स्वीकृतवान्। यद्यपि संयोगेन हरिदासः मुस्लिं कुटुम्बतः जातः ततः परं भगवान् चैतन्यः तन् भगवतः पवित्र नामस्य जपस्य आचार्यम् अकरोत्। हरे कृष्णाय कृष्ण कृष्णायेति हरे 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 राम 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 हरे हरे। भगवान् चैतन्यस्य सिद्धान्तः सार्वत्रिकः अस्ति। यः कृष्ण चैतन्य विज्ञानं ज्ञात्वा भगवतः सेवाया प्रवृत्तः स ब्राह्मणकुटुम्बजन्मतः उच्चतरपदस्थः इति स्वीक्रियते। सैव मूल सिद्धान्तः सर्वेषु वैदिक साहित्येषु भगवद्गीता श्रीमद्भागवतेषु विशेषेण स्वीकृतः। सर्वेषां शिक्षणं गोस्वामीगणं प्रति उन्नयनं च भगवतः चैतन्यस्य आन्दोलनस्य सिद्धान्तः द नेक्टर ऑफ डेवोशन इति ग्रन्थे उपदिष्टः अस्ति। माल्डाः मण्डलस्य रामखेल नाम्ना प्रसिद्धे ग्रामे चैतन्यः भ्रातरौ दबिराखासा साक्रमल्लिका च मिलितवान्। तदनन्तरं भ्रातरौ सर्वकार सेवाया निवृत्य चैतन्य भगवतः सम्मिलितुं निश्चयं कृतवन्तः। दबिराखासः पश्चात् रूप गोस्वामी भवितुम् अर्हति स्म। सः पदात् निवृत्तः भूत्वा सेवाकाले सञ्चितं सर्वं धनं सङ्गृहीतवान्। चैतन्यचरितामृते वर्णितं यत् तस्य सुवर्णमुद्रासु सञ्चितं कोटिरूप्यकाणां समं भवति स्म। महती नौकाम् अपि पूरयति स्म। सः धनं बहु अनुकरणीयरूपेण विभजति स्म यत् भक्तः विशेषेण मानवतायाः च सामान्यतया अनुसरणीयम्। तस्य सञ्चितधनस्य 50% कृष्णचैतन्येभ्यः ब्राह्मण वैष्णवेभ्यः वितरितं, 25% ज्ञातिभ्यः वितरितं तथा 25% आपत्कालीनव्ययस्य व्यक्तिगतकठिनतानां च विरुद्धं स्थापितम् आसीत्। पश्चात् यदा साक्रमल्लिका अपि निवृत्तिप्रस्तावम् अकरोत् तदा नवाबः अतीव व्याकुलः भूत्वा तं कारागारे निक्षिप्तवान्। परन्तु साकारमल्लिका पश्चात् श्रीसनातनगोस्वामी भवितुम् अर्हति स्म। सः भ्रातुः व्यक्तिगतधनस्य लाभं गृहीत्वा ग्रामस्य बैंकरस्य समीपे निक्षिप्तं धनं गृहीत्वा हुसैन शाहस्य कारागारात् पलायितवान्। एवं तौ भ्रातरौ चैतन्य महाप्रभुना सह मिलितौ। रूप गोस्वामी पश्चात् प्रयागे इलाहाबाद भारत चैतन्यं मिलित्वा तस्य पुण्यस्य दशाश्वमेधस्नानघाटे भगवान् तं 10 दिनानि निरन्तरम् उपदिशति स्म। भगवान् रूप गोस्वामी कृष्ण चैतन्य विज्ञानं विशेषेण उपदिष्टवान्। श्री चैतन्यस्य श्री रूप गोस्वामी प्रभुपाद पर्यन्तनेताः शिक्षा अस्माकं चैतन्यस्य शिक्षा इति पुस्तके कथिताः सन्ति। पश्चात् श्री रूप गोस्वामी प्रभुपादेन प्रकाशित शास्त्राणां गहनज्ञानेन विविध वैदिक साहित्येभ्यः प्रामाणिक सन्दर्भैः च भगवतः शिक्षायाः विस्तारः कृतः। श्रील श्रीनिवासाचार्यः षट् गोस्वामिभ्यः स्वप्रार्थनासु वर्णयत् यत् ते सर्वे न केवलं संस्कृते अपितु फार्सी अरबी इत्यादिषु विदेशीयभाषासु अपि उच्चविद्वान् आस्ताम्।
ते चैतन्य महाप्रभुस्य वैदिक ज्ञानस्य अधिकृत सिद्धान्तस्य आन्दोलनं स्थापितुं सर्वान् वैदिक शास्त्रान् अतीव परीक्षणेन अध्ययनं कृतवन्तः। वर्तमान कृष्ण चैतन्य आन्दोलनम् अपि श्रीलरूप गोस्वामी प्रभुपादस्य अधिकारेण आधारितम् अस्ति। अतः वयं सामान्यतः रूपानुगाः श्रीलरूप गोस्वामी प्रभुपादस्य पदानुयायिनहेति प्रसिद्धाः स्मः। अस्माकं मार्गदर्शनार्थमेव श्रीलरूप गोस्वामिना स्वस्य भक्तिरसामृत सिन्धु ग्रन्थं निर्मितं, यत् अधुना भक्ति अमृतरूपेण प्रस्तुतम् अस्ति। भक्तिति किम्? भक्ति इत्यस्य अर्थः भक्तिसेवा इति। प्रत्येकं सेवाया किञ्चित् आकर्षकं विशेषता भवति यत् सेवकं क्रमेण अग्रे च चालयति। अस्मिन् जगति अस्माकं प्रत्येकं नृत्यं किञ्चित् प्रकारेण सेवाया प्रवृत्तः भवति। तादृशसेवायाः प्रेरणा तस्मात् वयं यत् सुखं प्राप्नुमः तथैव पत्नीपुत्रस्नेहप्रेरितः कुलपुरुषः दिवारात्रौ कार्यं करोति। परोपकारी बृहत्तर कुटुंब प्रेमार्पण तथैव कार्यं करोति। राष्ट्रवादी च स्वदेशस्य देशवासिनः च कार्याय परोपकारी गृहस्थन् राष्ट्रवादी च या बलं चालयति सः रसः इति मृदुः सम्बन्धः प्रकारः यस्य रसः अतीव मधुरः अस्ति। भक्तिरसः लौकिक कार्यकर्तृभिः भोग्यमानस्य साधारणस्य रसस्य भिन्नः मृदुः। लौकिकाः श्रमिकाः इन्द्रियतृप्तिरूपेण अवगम्यमानस्य कस्यचित् प्रकारस्य रसस्य आस्वादनार्थं दिवारात्रौ अतीव परिश्रमं कुर्वन्ति। लौकिकस्य रसस्य रसवारस्य वा चिरं न तिष्ठति। अतः लौकिकाः श्रमिकाः सर्वदा स्वभोगस्थानं परिवर्तयितुं योग्याः भवन्ति। सप्ताहेन पूर्णं कार्यं कृत्वा व्यापारी न सन्तुष्टः भवति। अतः सप्ताहान्ते परिवर्तनम् इच्छन् सः एकं स्थानं गच्छति यत्र सः स्वव्यापारक्रियाकलापान् विस्मर्तुं प्रयते। ततः सप्ताहान्तः विस्मृतो व्यतीतवान् ततः परं पुनः स्वस्थानं परिवर्त्य स्वस्य वास्तविकव्यापारक्रियाकलापं पुनः आरभते। भौतिकसङ्गतिः किञ्चित् कालं यावत् स्थितिविशेषं स्वीकृत्य ततः परिवर्तनमिति अर्थः। अग्रे पश्चात् परिवर्तनस्य एषा स्थितिः तान्त्रिकदृष्ट्या भोगत्यागः इति प्रसिद्धा, यस्य अर्थः क्रमेण इन्द्रियभोगस्य त्यागस्य च स्थितिः। इन्द्रियभोगे वा वैराग्ये वा जीवः स्थिरं न तिष्ठति। परिवर्तनं नित्यं प्रचलति। वयं च राज्याद्वै सुखिनः भवितुं न शक्नुमः अस्माकं शाश्वत संवैधानिकस्थितेः कारणात्। इन्द्रियतृप्तिः चिरं न तिष्ठति। अतः कपल सुखं स्फुरत् सुखं वा उच्यते। यथा यः साधारणः कुलपुरुषः दिवारात्रौ अतीव परिश्रमं कृत्वा स्वकुटुम्बस्य सदस्येभ्यः आरामं दातुं सफलः भवति, सः तेन एकप्रकारस्य मृदुः आरम्भते। परन्तु तस्य समग्रं भौतिकसुखस्य उन्नतिः तस्य शरीरेण सह तत्क्षणमेव समाप्तं भवति। जीवनं समाप्तम्। अतः नास्तिकवर्गस्य मनुष्याणां कृते मृत्युः ईश्वरस्य प्रतिनिधित्वेन गृह्यते। भक्तः भक्तिसेवाद्वारा ईश्वरस्य सान्निध्यं साक्षात्करोति। नास्तिकः तु मृत्युरूपेण ईश्वरस्य सान्निध्यं साक्षात्करोति। मृत्योः समये सर्वं समाप्तं भवति। जीवनस्य नूतनम् अध्यायं नूतने परिस्थितौ आरम्भणीयं। सम्भवतः अन्तिमापेक्षया उच्चतरं वा न्यूनतरं वा। कस्मिन् अपि कार्यक्षेत्रे राजनीतिक सामाजिक राष्ट्रीय अन्तर्राष्ट्रीय अथवा अस्माकं कार्याणां परिणामः जीवनस्य अन्तेन सह समाप्तः भविष्यति। तत् निश्चितम्। भक्तिर्सन्तु भगवतः पारमार्थिक प्रेम सेवाया रमितः मृदुः जीवनान्तेन स न समाप्तः नित्यं वर्ते। तस्मादमृतोच्यते यत् न म्रियते किन्तु नित्यं वर्ते। एतत् सर्वेषु वैदिक साहित्येषु पुष्टिः भवति। भगवद्गीता कथ्यति यत् भक्तिर्सस्य किञ्चित् उन्नतिः भक्तन्महत्यमात् सङ्कटात् तारितुं शक्नोति यत् परजन्मनि मानवत्वस्य अवसरं त्यक्तुं शक्नोति। सामाजिक जीवने पारिवारिक जीवने परोपकारस्य राष्ट्रवादस्य समाजवादस्य
साम्यवादस्य इत्यादीनां बृहत्तरे पारिवारिकजीवने वा अस्माकं भावनाभ्यः उत्पन्नाः रसाः कस्यचित् अग्रिमं जीवनं मानवत्वेन भविष्यति इति गारण्टी न ददति। वयं वर्तमानजीवने अस्माकं वास्तविकक्रियाकलापैः अस्माकम् अग्रिमं जीवनं सज्जीकुर्मः। वर्तमानदेहे तस्य कर्मणः परिणामेन जीवस्य शरीरविशेषः अर्पितः भवति। एतानि कार्याणि दैवः अथवा ईश्वरस्य अधिकारः इति प्रसिद्धेन श्रेष्ठेन अधिकारेण गृह्यन्ते। अयं दैवः भगवद्गीतायाः सर्वस्य प्रधानकारणत्वेन व्याख्यातः। श्रीमद्भागवते च पुरुषः दैवनेत्रेणेन परं शरणं गृह्णाति इति उक्तम्। परमाधिकारस्य निरीक्षणेन इत्यर्थः। साधारणे अर्थे दैवः नियति इति व्याख्यातः। दैवस्य पर्यवेक्षणेन अस्मान् 84 लाख रूपेभ्यः चयनितं निकायं ददाति। विकल्पः अस्माकं चयनस्य आधारेण न भवति, अपितु अस्माकं दैवानुसारेण अस्मान् प्रदत्तः भवति। यदि अस्माकं शरीरं सम्प्रति कृष्णचेतनायाः कार्येषु प्रवृत्तं भवति तर्हि अस्माकम् अग्रिमं जीवने न्यूनातिन्यूनं मानवशरीरं भविष्यति इति गारण्टी अस्ति। कृष्णचेतनायाः निरतः मानवः भक्तियोगस्य क्रमं सम्पन्नं कर्तुं असमर्थः अपि मानवसमाजस्य उच्चतर विभागेषु जन्म प्राप्नोति। येन सः स्वयमेव कृष्णचेतनायाः स्वस्य उन्नतिं प्रवर्तयितुं शक्नोति। अतः कृष्णचेतनायाः सर्वाणि सच्चिदानन्दक्रियाः अमृताः स्थायी वा भवन्ति इति द नेक्टर ऑफ डिवोशन इति विषय। भक्ति के लाभ 32 एषा शाश्वत संगतिः भक्ति अमृतस्य अध्ययनेन गंभीर छात्रेण अवगन्तुं शक्यते। 32 कृष्णचैतन्यस्य वा ग्रहीणं तत्क्षणमेव चिन्तारहितं शुभं जीवनं प्राप्स्यति। पारमार्थिक सत्त्वस्य आशीर्वादं च दास्यति। एवं मुक्तिमूल्यं न्यूनीकृत्य भक्तिर्स एव मुक्तिभावं जनितुं पर्याप्तः, यतः सः परमेश्वरस्य कृष्णस्य ध्यानमाकर्षयति। सामान्यतया नवयुवकाः भक्ताः कृष्णम् अथवा ईश्वरं द्रष्टुम् उद्विग्नाः भवन्ति, परन्तु ईश्वरः अस्माकं वर्तमान भौतिकरूपेण कुण्ठितेन्द्रियः द्रष्टुं वा ज्ञातुं वा न शक्यते। भक्ति अमृते यथा अनुशंसिता भक्ति प्रक्रिया क्रमेण जीवनस्य भौतिक स्थित्याः आध्यात्मिक स्थितौ उन्नतिं करिष्यति। यत्र भक्तः सर्वेभ्यः पदेभ्यः शुद्धः भवति इन्द्रियाणि तदा भक्तिर्स सम्पर्कं सत्लं भवितुमर्हन्ति। यदा शुद्धेन्द्रियाणि भगवतः सेवायां प्रयुज्यन्ते तदा भक्तिर्स जीवने स्थितः भवति। अस्मिन् पारमार्थिक भक्तिर्शब्दे कृष्णस्य तृतीयार्थं यत् किमपि कर्म कृतं तत्सदा आनन्दं प्राप्तुं शक्यते। एवं भक्तिनिवृत्ते सर्वे रसाः मृदुः वा नित्यत्वं परिणमन्ति। आदौ आचार्यस्य गुरुस्य वा मार्गदर्शनेन नियमानुसारेण प्रशिक्षितः भवति। क्रमेण उन्नते सत्ते भक्तिसेवा स्वयमेव कृष्णसेवायां स्वतः स्फूर्तः उत्सुकः भवति। द्वादश विधाः रसाः सन्ति, ये भक्ति अमृते व्याख्याताः। कृष्णेन सह अस्माकं सम्बन्धं पञ्चसु प्राथमिक रसेषु नवीनीकरणं कृत्वा वयं पूर्णज्ञानेन आनन्देन च शाश्वतं जीवितुं शक्नुमः। जीवनस्य मूलसिद्धान्तः अस्ति यत् अस्माकं कस्यचित् प्रेम्णः सामान्यप्रवृत्तिः भवति। अन्यस्य प्रेम्णा विना कोऽपि जीवितुं न शक्नोति। एषा प्रवृत्तिः प्रत्येकस्मिन् जीवे वर्तते। व्याघ्रसदृशस्य पशुस्य अपि न्यूनातिन्यूनं सुप्तावस्थायां एषा प्रेम प्रवृत्तिः भवति। मनुष्येषु च अवश्यमेव वर्तते, परन्तु लुप्तबिन्दुः अस्ति यत् अस्माकं प्रेम कुत्र विश्रामं कर्तव्यं येन सर्वे सुखिनः भवेयुः। वर्तमानक्षणे मानवसमाजः स्वदेशं वा परिवारं वा स्वस्य व्यक्तिगतं आत्मनः वा प्रेम कर्तुं शिक्षयति, परन्तु प्रेम प्रवृत्तिः कुत्र विश्रामं कर्तव्या इति सूचना नास्ति येन सर्वे सुखिनः भवितुमर्हन्ति। सः गम्यमानः बिन्दुः कृष्णः अस्ति। भक्ति अमृतं च अस्मान् शिक्षयति यत् कृष्णस्य प्रति अस्माकं मूलप्रेमस्य उत्तेजनं कथं करणीयम्। तस्मिन् स्थाने कथं स्थितव्यं यत्र वयं स्वस्य आनन्दमय जीवनस्य आनन्दं लब्धुं शक्नुमः। प्राथमिकपदे बालकः स्वमातापितरौ ततः स्वभ्रातृभगिनीभ्यः प्रेम करोति। नित्यं वर्धमानः सः स्वपरिवारं, समाजं, समुदायं, देशं, राष्ट्रम्,
अथवा समग्रं मानवसमाजम् अपि प्रेम्णा आरभते, किन्तु प्रेमप्रवृत्तिः सर्वमानवसमाजस्य प्रेम्णा अपि न तृप्ता। सा प्रेमप्रवृत्तिः अपूर्णतया पूर्णा। तिष्ठत् यावत् वयं न जानीमः यत् परमो प्रियः कोऽस्ति अस्माकं प्रेम, तदा एव पूर्णतया तृप्तुं शक्यते यदा स कृष्णे विश्रामं प्राप्नोति। एषः विषयः द नेक्टर ऑफ डेवोशन इत्यस्य युगे पदार्थः च अस्ति यतस्मान् पञ्चसु भिन्नभिन्नतीन्द्रिय मृदुषु कृष्णं कथं प्रेम्णा कर्तव्यमिति शिक्षयति। असीम प्रेम अस्माकं प्रेम्णः प्रवृत्तिः यथा प्रकाशस्य वायुस्य वा स्पन्दनं विस्तारति तथा विस्तारं प्राप्नोति, परन्तु तस्य अन्तः कुत्र भवति इति वयं न जानीमः। भक्ति अमृतम कृष्ण प्रेम सुलभ विधिना प्रत्येकं जीवस्य सम्यक् प्रेम विज्ञानं शिक्षयति। संयुक्त राष्ट्र संघ इत्यादिभिः महत् प्रयत्नः अपि मानवसमाजस्य शान्तिं सौहार्दं च निर्मातुं वयं असफलाः स्मः, यतो हि वयं सम्यक् पद्धतिं न जानीमः। विधिः अतीव सरला, परन्तु शीतलशिरसा अवगन्तुं भवति। भक्ति अमृतेन सर्वेषां मनुष्याणां कृते श्रीकृष्ण परम पुरुष प्रेमस्य सरल प्राकृतिक विधिः कथं कर्तव्या इति शिक्षयति। यदि वयं कृष्ण प्रेमं शिक्षेम तर्हि प्रत्येकं जीवं सदैव च प्रेम कर्तुम् अतीव सुलभम् अस्ति। वृक्षमूले जलं पातुं वा उदरन् भोजनं वा यथा वृक्षस्य मूलं जलं पातुं वा उदरन् प्रति अन्नं प्रदातुं वा विधिः सार्वत्रिकरूपेण वैज्ञानिकः व्यावहारिकः च अस्ति। यथा अस्माकं प्रत्येकस्य अनुभवः अस्ति, सर्वे सम्यक् जानन्ति यत् यदा वयं किमपि खादामः अनेषु शब्देषु वा यदा वयम् अन्नं उदरं स्थापयामः तदा तादृशक्रियायाः निर्मितशक्तिः सदा सम्पूर्णशरीरे वितरिता भवति, तथा च यदा वयं मूले जलं पातयामः तदा एवं निर्मितशक्तिः सदा बृहत्तमस्य वृक्षस्य अपि समग्रतया वितरिता भवति। न हि वृक्षस्य भागेन सिञ्चनं कर्तुं शक्यते, न च शरीरस्य भिन्नभिन्नाङ्गानां पृथक् पृथक् पोषयितुं शक्यते। भक्ति अमृतम् अस्मान् शिक्षयिष्यति यत् एकं स्विचं कथं परिवर्तयितव्यं यत् तत्क्षणमेव सर्वं सर्वत्र प्रकाशिष्यति। यः एतत् विधिं न जानाति सः जीवनस्य अर्थं चूक्ति। यावत् भौतिकावश्यकतानां विषयः अस्ति, वर्तमानक्षणे मानवसभ्यता आरामेण जीवने अतीव उन्नता अस्ति, परन्तु तदपि वयं सुखिनः न स्मः, यतः वयं विषयं चूक्यामः। जीवनस्य भौतिकसुखानि एव अस्मान् सुखी कर्तुं न पर्याप्ताः। अस्माकम् असन्तुष्टेः मूलकारणम् अस्ति यत् भौतिकजीवनपद्धत्याः महती उन्नतिं कृत्वा अपि अस्माकं सुप्तप्रेमप्रवृत्तिः न सिद्धा। भक्ति अमृतम् अस्मान् व्यावहारिकसङ्केतान् दास्यति यत् वयं कथं भक्तिसेवायां सम्यक् निरता अस्मिन् भौतिकलोके जीवितुं शक्नुमः, एवं च अस्मिन् जीवने परे च सर्वान् इच्छान् पूरयितुं शक्नुमः। भक्ति अमृतं भौतिकजीवनस्य कस्यापि मार्गस्य निन्दा कर्तुं न प्रस्तुतं, किन्तु धर्मविदः दार्शनिकानां सामान्यतया जनानां च कृते कृष्णप्रेमस्य सूचना दातुं प्रयत्नः अस्ति। निर्विकारं जीवेत्, तत्सह कालं तु कृष्णप्रेमस्य कला शिक्षयेत्। वर्तमानक्षणे वयं प्रेमप्रवृत्तेः उपयोगाय तावन्तः उपायाः विष्करोमः, परन्तु वस्तुतः वयं वास्तविकं बिन्दुं चूक्यामः। कृष्णे वयं वृक्षस्य सर्वान् भागान् सिञ्चामः, परन्तु वृक्षस्य मूलं गम्यामः। वयं सर्वथा शरीरं सुस्थं स्थापितुं प्रयत्नशीलाः स्मः, परन्तु उदरं प्रति अन्नं दातुम् उपेक्षां कुर्मः। कृष्णस्य लुप्तः आत्मनः अपि लुप्तः इत्यर्थः। वास्तविक आत्मसाक्षात्कारः कृष्णस्य साक्षात्कारः च युगपत् गच्छन्ति। यथा प्रातः काले आत्मनः दर्शनं सूर्योदयमपि दर्शनमित्यर्थः। सूर्यप्रकाशेन विना न कश्चित् आत्मानं द्रष्टुं शक्नोति, तथा च यावत् कृष्णं न साक्षात्कृतं तावत् आत्मसाक्षात्कारस्य प्रश्नः नास्ति। शुद्ध भक्त का परिभाषा रूप गोस्वामिना स्वभक्तिरसामृत सिंधु ग्रंथे यथा दत्ता शुद्ध भक्तस्य परिभाषा एवं संक्षेपेण वक्तुं शक्यते तस्य सेवानुकूला कृष्णापेक्षया च सदा। एतादृशानां कृष्णचेतनकर्मणा शुद्धता स्थापितुं सवेदाः भौतिककामेभ्यः
दार्शनिकेभ्यः अनुमानेभ्यः च मुक्तिः भवितुमर्हति। भगवतः सेवा विहाय यः कोऽपि कामः कामः उच्यते। तथा च दार्शनिक अनुमानम् इति अनुमानं तादृशं निर्दिश्य यत् अन्ते शून्यतया अथवा अवैयक्तिकतया निष्कर्षं प्राप्नोति। कृष्णचेतनस्य कृते एषः निष्कर्षः निष्प्रयोजनः अस्ति। दुर्लभतया एव दार्शनिकेन अनुमानेन वासुदेवस्य कृष्णस्य वा पूजायाः निष्कर्षः प्राप्तुं शक्यते। एतत् भगवद्गीताया एव पुष्टिः भवति। तर्हि दार्शनिकानुमानस्य परमान्तः कृष्ण एव भवितुमर्हति, यत् कृष्ण एव सर्वकारणानां कारणम्, अतः तस्मै समर्पणं कर्तव्यमिति अवगमनेन यदि तत्परमं लक्ष्यं सिद्धं भवति तर्हि दार्शनिक उन्नतिः अनुकूला भवति। परन्तु यदि दार्शनिकानुमानस्य निष्कर्षः शून्यता वा अवैयक्तिकता वा भवति तर्हि सा न भक्तिः, कर्म, फलकर्म वा कदाचित् संस्कारात्मकं ज्ञायते। वेदेषु वर्णितः कर्मभिः बहुआकृष्टाः बहवः जनाः सन्ति। किन्तु यदि कृष्ण अन्यावगत्य केवलं संस्कार कर्मणि आकृष्टाः भवति तर्हि तस्य क्रियाः कृष्णचेतनायाः प्रतिकूलाः भवन्ति। वस्तुतः कृष्णचेतना केवलं कृष्णस्य श्रवणं, तस्य विषये जपं, तस्य स्मरणमित्यादिषु आधारितं भवितुम् अर्हति। श्रीमद्भागवते नवम्बर भिन्नाः प्रक्रियाः वर्णिताः। तत्रिक्तं सर्वं कृतं कृष्णचैतन्यस्य प्रतिकूलं भवति। श्रीरूप गोस्वामिना अपि नारदपञ्चरात्रात् परिभाषा उद्धृता यथा सर्वाभिधानविहीना कृष्णचैतन्येन सवदूषण शुद्धिर्भवेत् तस्य शुद्धतादात्म्यं प्रतिपदेति यस्मिन् सह इन्द्रियाणि स्वामिने सेवाया प्रयोजयतीति। अतः यदा अस्माकम् इन्द्रियाणि वास्तविकस्वामिनाय कृष्णाय नियोजिताः भवन्ति तदा सा कर्मभक्तिसेवा उच्यते। अस्माकं सशर्तावस्थाया अस्माकम् इन्द्रियाणि शरीरस्य आग्रहणा सेवाया प्रवृत्ताः भवन्ति। यदा कृष्णादेशनिष्पादने समानेन्द्रियाणि प्रवर्तन्ते तदा अस्माकं कर्मभक्ति उच्यते। यावत् कश्चित् कुलस्य, कस्यचित् समाजस्य, कस्यचित् राष्ट्रस्य वा इति परिचयं करोति तावत् सः पदनाम्भिः वृत्तः इति उच्यते। यदा कश्चित् पूर्णतया अवगतः भवति यत् सः कस्यापि कुटुम्बस्य, समाजस्य, देशस्य वा नास्ति अपितु कृष्णस्य शाश्वत सम्बन्धी अस्ति, तदा सः अवगच्छति यत् तस्य ऊर्जा न तथा स्थित कुटुम्बस्य, समाजस्य, देशस्य वा हिताय न अपितु हिताय नियोक्तव्या इति कृष्णस्य हितम्। इदं प्रयोजनशुद्धिः कृष्णचेतनाया शुद्धभक्तिमञ्च कृष्णाय अभिनय भक्ति साररेषा भक्ति सेवा एक प्रकारस्य संवर्धनम् अस्ति। निष्क्रियत आरोचमानानां ध्यानार्पण वा समयं समर्पयितुं रोचमानानां जनानां कृते न केवलं निष्क्रियता। एतत् इच्छन्तीनां जनानां कृते अनेकाः भिन्नाः पद्धतयः सन्ति, परन्तु कृष्णचेतनायाः संवर्धनं भिन्नम् अस्ति। श्रीरूप गोस्वामिना अस्मिन् सन्दर्भे यः शब्दविशेषः प्रयुक्तः सः अनुशीलनः पूर्वगुरुणा आचार्याणाम् अनुसरणं कृत्वा संवर्धनमिति वा कृषिः इति वद्मात्रेण क्रियाकलापस्य उल्लेखः करणीयः। क्रियाकलापं विना चैतन्यमेव अस्मान् साहाय्यं कर्तुं न शक्नोति। सर्वाणि कार्याणि द्वयोः वर्गयोः विभक्ताः भवेयुः। एकः वर्गः कस्यचित् लक्ष्यस्य प्राप्त्यर्थं भवति, अपरः कस्यापि प्रतिकूल परिस्थिति प्रहाराय भवति। संस्कृते एतानि कार्याणि प्रावृत्य निवृत्य सकारात्मकं नकारात्मकं च कर्मेति उच्यन्ते। नकारात्मकक्रियायाः अनेकानि उदाहरणानि सन्ति। यथा रोगग्रस्तस्य रोगस्य अधिकं दुर्गतिम् अकुर्वन् सावधानः भूत्वा औषधं सेवितुम् अर्हति। आध्यात्मिकजीवनं संवर्धयन्तः भक्तिं कुर्वन्तः सदा कर्मणि प्रवृत्ताः भवन्ति। एतादृशं कार्यं शरीरेण वा मनसा वा कर्तुं शक्यते। चिन्तनं, भावः, इच्छा च सर्वाणि मनसः क्रियाकलापाः सन्ति। यदा वयं किमपि कर्तुम् इच्छामः तदा क्रियाकलापः स्थूलशरीरमिन्द्रियैः प्रकटितः भवति। एवं मनसि कर्मसु कृष्णस्य चिन्तनं कर्तुं प्रयत्नः करणीयः। तस्य प्रीतिः कथं करणीयः इति योजना कर्तुं प्रयत्नः करणीयः। महान् आचार्याणाम्
व्यक्तिगत गुरुणा च पदानुसरणमनुसृत्य शरीरस्य कर्मस्य कर्म कर्म च कृष्ण चेतनः भगवतः महिमा प्रवचने स्ववचनं नियोजति इति कीर्तनम्। मनसा च कृष्ण चेतनः भगवतः कर्माणि सर्वदा चिन्तयति यथा स कुरुक्षेत्रे युद्धक्षेत्रे वदति वा स्वभक्तः स वृन्दावने स्वस्य नानाक्रीडासु प्रवृत्तः अस्ति। एवं भगवतः कर्माणि लीलाश्च सदा चिन्तयितुं शक्यन्ते। एषा कृष्णचैतन्यस्य मानसिक संस्कृतिः। ततएव वयं शरीरक्रियाभिः सेवानि दातुं शक्नुमः, परन्तु एतादृशाः सर्वे कार्याणि कृष्णेन सह सम्बन्धे एव भवेयुः। शिष्यक्रमेण कृष्णस्य प्रत्यक्षप्रतिनिधित्वेन सच्चिदानन्दे गुरुणा सह आत्मनः संयोजनेन एषः सम्बन्धः स्थापितः भवति। अतः शरीरेण सह कृष्णचेतनकर्म निष्पादनं गुरुणा निर्देशितं ततः श्रद्धया कर्तव्यम्। गुरुणा सह सम्बन्धः दीक्षा उच्यते। गुरुणा दीक्षा तिथितः कृष्ण चैतन्य संवर्धक पुरुषस्य च सम्बन्धः स्थापितः भवति। सच्चिदानंद गुरुणा दीक्षा विना कृष्ण चेतनायाः वास्तविकः सम्बन्धः कदापि न भवति। कृष्ण चैतन्यस्यैषा संवर्धनं न भौतिकम्। भगवतः सामान्य शक्तयः त्रीणि सन्ति यथा बाह्य शक्ति, आंतरिक शक्ति, सीमांत शक्तिः च। प्राणिन असीमांत शक्तिः कथ्यते। भौतिकं ब्रह्माण्डं प्रकटीकरणं बाह्य शक्ति अथवा भौतिक शक्ति क्रिया। अथांतरिक शक्ति व्यक्ति आध्यात्मिकः जगत्। सीमांत शक्ति इति जीवाः जघन्य बाह्य शक्त्याः अधीनं कार्यं कुर्वन्तः द्रव्यं कुर्वन्ति। यदा च ते आंतरिक आध्यात्मिक शक्त्या अंतर्गतं कार्याणि कुर्वन्ति तदा तेषाः क्रियाः कृष्ण चेतना इति उच्यन्ते। ये महात्मनाः महाभक्ताः वा ते भौतिक शक्तेः मन्त्रेण न वर्तन्ते, अपितु आध्यात्मिक शक्तेः रक्षणेन कार्यं कुर्वन्ति इति भावः। भक्तिसेवाया कृष्णचेतनाया वा यत् किमपि कार्यं क्रियते तत् प्रत्यक्षतया आध्यात्मिक शक्तिवशेन भवति। अनेषु शब्देषु ऊर्जा एक प्रकारस्य बलमस्ति। एतत् बलं सद्गुरुस्य कृष्णस्य च दयायाः आध्यात्मिकीकरणं कर्तुं शक्यते। कृष्णदास कविराज गोस्वामी कृत चैतन्य चरितामृते श्रीचैतन्य श्रीकृष्ण प्रसादेन सच्चिदानन्दे गुरु संपर्कं प्राप्नोति इति श्रीचैतन्य कथयति। आध्यात्मिक जीवने गंभीरस्य कृष्णः सद्गुरुस्य संपर्कं कर्तुं बुद्धिं ददाति। ततः गुरु प्रसादेन कृष्ण चेतनाया उन्नतः भवति। एवं प्रकारेण कृष्ण चैतन्यस्य समग्र न्याय क्षेत्रं प्रत्यक्षतया आध्यात्मिक शक्तेः कृष्णस्य आध्यात्मिक गुरुस्य च अंतर्गतं भवति। शुद्ध भक्ति सेवा परिभाषा पूर्वाचार्यतः अनुसरणं कृत्वा भक्ति विवरणानि अधिकृतानि भक्ति विवरणानि श्रीरूप गोस्वामिना उक्ते संक्षेपेण वक्तुं शक्यन्ते। प्रथम श्रेणी भक्ति सेवा कृष्ण चेतनाया पूर्णतया प्रवृत्ता सेवने प्रवृत्त्या ज्ञायते भगवन्तं अनुकूलतया इति। प्रतिकूलतया कृष्ण चैतन्येऽपि स्यादिति अभिप्रायः, परन्तु तत् शुद्ध भक्तिरूपेण गणितुं न शक्यते। शुद्धा भक्ति सेवा कस्यापि लाभस्य वा इन्द्रियातृप्तेः वा इच्छायाः विना भवेत्, यतः एते कामाः फलात्मकक्रियाभिः दार्शनिक अनुमानैः च संवर्धिताः भवन्ति। सामान्यतया जनाः किञ्चित् भौतिकलाभं प्राप्तुं भिन्नभिन्नक्रियासु प्रवृत्ताः भवन्ति। यदा तु अधिकांशः दार्शनिकाः शब्दजुगाडस्य अनुमानस्य च खण्डानां माध्यमेन पारलौकिक साक्षात्कारस्य प्रस्तावने निरताः भवन्ति। शुद्धा भक्तिसेवा सर्वदा एतादृशः फलप्रतिक्रियाभिः दार्शनिक अनुमानैः च मुक्ता भवितुमर्हति। स्वतः स्फूर्त प्रेम सेवा द्वारा अधिकारिभिः कृष्ण चेतना अथवा शुद्ध भक्ति सेवा शिक्षितव्या भवति। शुद्ध भक्ति की षट विशेषता तदनंतरं रूपा गोस्वामी शुद्ध भक्ति से षट अद्वितीय विशेषता ददाति। 1. शुद्ध भक्ति सेवा सर्वविध दुःखात् तत्क्षणं निवृत्ति मानयति। 2. शुद्ध भक्ति सेवा सर्वमंगलानां आरंभाय। 3. शुद्ध भक्ति सेवा स्वयमेव पारमार्थिक सुखं स्थापयति। 4. शुद्धा भक्ति सेवा दुर्लभा इव सिद्ध्यति। 5. विमुक्ति संकल्पनामपि उपहसन्ति शुद्ध भक्ति सेवकाः। 6.
शुद्ध भक्ति सेवा कृष्णस्य आकर्षणस्य एकमात्रं साधनम्। कृष्णः सर्वकर्षकः, शुद्ध भक्ति तुल्यम् अपि आकर्षयति। शुद्धा भक्ति सेवा कृष्णात् अपि पारमार्थिकतया बलवती इति भावः कृष्णस्य आन्तरिकशक्तित्वात्। 1. कृष्ण चेतना सर्वभौतिक दुःखात् निवृत्तिमानिति भगवद्गीताया सर्वान् योगान् त्यक्त्वा तस्मै समर्पयेत् इति भगवान् वदति। भगवान् अपि तत्र स्ववचनं ददाति यत् सः समर्पणात्मानं सर्वपापकर्मणा प्रतिक्रियाभ्यः रक्षिष्यामीति। श्रीरूप गोस्वामिः कथयति यत् पापकर्मा दुःखानि पापैः अस्माकं पूर्वजीवने कृतपापैः च भवन्ति। सामान्यतः ज्ञानात् पापकर्म करोति, परन्तु अज्ञानं प्रतिक्रिया दुःखानि परिहरतु न बहानानि। पापकर्म विविधा प्रधाय च अपरिपक्वाः। ये पाप कार्यान्वयन वर्तमानक्षणे दुःखं प्राप्नुमः ते प्रौढाः उच्यन्ते। अस्माकं अन्तः संगृहीताः बहवः पापाः येषां कृते अस्माभिः अद्यापि न दुःखं प्राप्तं ते अपरिपक्वाः इति मन्यन्ते। यथा कश्चन पुरुषः अपराधं कृतवान् परन्तु तदर्थम् अद्यापि न गृहीतः, अधुना तस्य ज्ञापनमात्रेण गृहीतत्वं प्रतीक्षते। तथा च केषाञ्चन पापकर्मणः कृते वयं भविष्ये दुःखानि प्रतीक्षामहे, अनेषां प्रौढानां कृते वर्तमानक्षणे दुःखं प्राप्नुमः। एवं पापकर्मणा तत्सहक्तदुःखानां च शृङ्खला भवति। एतेषां पापानां कारणेन सशर्तात्मजीवनं परञ्जीवनमन्याप्यते। सः वर्तमानजीवने स्वस्य पूर्वजीवनात् पापकर्मणा परिणामान् पीडयति। तावत् पर्यन्तं सः स्वस्य भविष्यजीवनस्य कृते अधिकानि दुःखानि सृजति। यदि कश्चित् दीर्घकालीनारोग्यः, यदि कश्चित् विधिनिमित्तं पीडितः अस्ति, यदि कश्चित् नीच अवनीत कुटुम्बे जातः, अशिक्षितः अथवा अत्यन्तं कुरूपः अस्ति चेत् प्रौढाः पापाः प्रदर्श्यन्ते। पूर्वपापकर्मणां बहवः परिणामाः सन्ति येषां कृते वयं वर्तमानक्षणे दुःखं प्राप्नुमः। भविष्ये वयं वर्तमान पापकर्मणः कारणेन दुःखं प्राप्नुमः, परन्तु एताः सर्वाः पापकर्मणा प्रतिक्रियाः तत्क्षणमेव निवारयितुं शक्यन्ते यदि वयं कृष्णचेतना प्रति गच्छामः। अस्य प्रमाणरूपेण रूप गोस्वामी श्रीमद्भागवतस्य 11.14-19 श्लोकम् उद्धृतवान्। अयं श्लोकः श्रीकृष्णस्य उद्धवस्य निर्देशस्य सम्बन्धी अस्ति, यत्र सः कथयति यत् मम प्रिय उद्धव, मम भक्ति सेवा प्रज्वलितः अग्निः वस्ति यः भस्मरूपेण दहति, तस्मै प्रदत्तं असीमितमीन्धनमिति। यथा प्रज्वलितः अग्निः किमपि परिमाणमीन्धनं भस्मं कर्तुं शक्नोति, तथा कृष्णचेतनाया भगवतः भक्तिसेवा पापकर्मणा सर्वमीन्धनं दहितुं शक्नोति। यथा गीताया अर्जुनः युद्धं पापं मन्यते स्म, परन्तु कृष्णः स्वक्रमेण युद्धक्षेत्रे तं नियोजयति स्म, अतः युद्धं भक्तिसेवा अभवत्। अतः अर्जुनस्य पापप्रतिक्रिया न कृता। श्रीरूपा गोस्वामी श्रीमद्भागवतस्य तृतीयकान्तस्य 3.33-6 श्लोकम् उद्धृत्य देवहूतिः स्वपुत्रं कपिलदेवं कृष्णावतारं सांख्यं नामयोगप्रकारं उपदिष्टं सम्बोधयति। प्रभो भगवन् श्रवणोत्पाद्य भक्तिः न विधाः सन्ति। यः कश्चित् तव लीलाः शृणोति, यः तव महिमा जपति, यः त्वा नमस्कृत्य, यः त्वा चिन्तयति, एवं प्रकारेण न विधिवन् भक्तिं करोति। स्वभक्षक कुटुम्बे जातः अपि मनुष्यस्य अधमश्रेणी सदैव यज्ञं कर्तुं योग्यः भवति इति। तथा च कथं सम्भवति यत् यः कोऽपि वास्तवतः पूर्णकृष्णचैतन्येन भक्तिसेवाया प्रवृत्तः न शुद्धः अभवत्? न सम्भवति। कृष्णचैतन्य भक्तिनिरतः सर्वपापकर्मदूषणेभ्यः मुक्तः सन्देहः। अतः भक्तिसेवाया पापकर्मणा सर्वविधप्रतिक्रियाणां वास्तविकरूपेण निरर्थक शक्तिः भवति। तथापि भक्तः पापकर्म न कर्तुं सर्वदा सज्ञः भवति, एषा तस्य भक्तत्वेन विशिष्टा योग्यता। एवं श्रीमद्भागवतेन उपन्यत् स्वभक्षक कुटुम्बेऽपि जातः स भक्तिसेवनेन वेदानुशंसित कर्मानुष्ठानेषु भागं ग्रहीतुं योग्यः भवितुमर्हति।
अस्मिन् वचने अन्तर्निहितन्यत् शुभक्षुत् कुटुम्बे जातः व्यक्तिः सामान्यतया यज्ञस्य वा योगे न भवति। वेदानुशंसिताना कर्मणा प्रभारी पुरोहित जाति ब्राह्मण क्रम उच्यते। यावत् ब्राह्मणः न भवति तावत् तान् कर्तुं न शक्नोति। ब्राह्मणकुले शुभक्षकुले वा पूर्वकर्म न जायते। शुभक्षकुले जायते चेत् तस्य पूर्वकर्म सर्वं पापमासीत् इति भावः। परन्तु यदि तादृशोऽपि भक्तिमार्गं स्वीकृत्य भगवतः पवित्रनामानि जपितुम् आरभते, हरे कृष्णाय कृष्ण कृष्णाय हरे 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 रामाय राम रामाय हरे हरे सहस्र अस्ति एकदा संस्कारानुष्ठानं कर्तुं योग्यं, तस्य पाप प्रतिक्रिया सदैव निष्प्रभावीकृता इति भावः। पद्मपुराणे उत्पन्नत् पापकर्मणः चतुर्विधः प्रभावः यथा 1. अध्यापनफलितः प्रभावः, 2. बीजरूपेण शयितः प्रभावः, 3. यह प्रभावः पूर्वमेव प्रौढः, 4. यह प्रभावः प्रायः प्रौढः भवति। इमे चत्वारः सर्वेऽपि प्रभावाः सदैव विजयन्ते ये भगवते विष्णवे समर्प्य पूर्ण कृष्ण चैतन्येन तस्य भक्तिसेवायां प्रवृत्ताः भवन्ति। प्रायः प्रौढः इति वर्णिताः ते प्रभावाः सम्प्रति यस्मात् दुःखेन पीडिताः सन्ति। बीजरूपेण शयनाः इति प्रभावाः हृदयस्य कुरे भवन्ति, यत्र बीजसदृशाः पापकामानां निश्चितः भण्डारः भवति। कूटम् इति संस्कृतशब्दस्य अर्थः अस्ति यत् ते बीजस्य उत्पादनार्थं प्रायः सज्जाः भवन्ति अथवा बीजस्य प्रभावः अपरिपक्वः प्रभावः इति प्रकरणं निर्दिष्टे यत्र अंकुरः न आरभ्यते। अस्मात् पद्मपुराणवचनात् द्रव्यदूषणं सूक्ष्मं ज्ञायते। तस्य आरम्भे तस्य फलञ्च कथञ्च तादृशं परिणामं दुःखरूपं भुङ्क्ते इति च महती श्रृङ्खलायाः भाग्यः। यदा कश्चन रोगः गृह्णाति तदा प्रायः रोगस्य कारणं कुतः उत्पन्नः कथं परिपक्वः भवति इति ज्ञातुम् अतीव कठिनं भवति। व्याधिदुःखं तु न सहसा भासते, वस्तुतः समयः भवति। यथा च चिकित्साक्षेत्रे सावधानताया वैद्यः दूषणस्य वृद्धिं निवारयितुं टीकां प्रविशति। अस्माकं पापकर्मणं बीजानां सर्वाणि फलानि निवारयितुं व्यावहारिकं इंजेक्षनं केवलं कृष्णचेतनाया प्रवृत्तिः। अजामिला एकः पापी रक्षितः। अस्मिन् सन्दर्भे शुकदेवः श्रीमद्भागवतस्य 6 काण्डो 6.2-17 अजामिलस्य कथां वदति। यस्याः जीवनं सुन्दरं कर्तव्यं च ब्राह्मणरूपेण आरब्धं किन्तु यौवनकाले वेश्याया सर्वथा दूषितं जातं। तस्य दुष्टजीवनस्य अन्ते नारायणाय कृष्णाय इति नाममात्रेण सः एतावत् पापं कृत्वा अपि ताडितः अभवत्। शुकदेवः दर्शयति यत् तपः, दानं, पापकर्मणः कर्माणि च अनुशंसितानि प्रक्रियाः, परन्तु तानि कृत्वा पापकां बीजं हृदयात् अपसारयितुं न शक्यते। यथा अजामिले यौवनकाले आसीत्। इदं पापं कां बीजं कृष्णचैतन्ये प्राप्तः दूरीकर्तुं शक्यते। एतत् च श्रीचैतन्यं महाप्रभुना अनुशंसित महामन्त्रस्य हरिकृष्णमन्त्रस्य वा जपेन अतीव सुलभतया साधितुं शक्यते। अर्थात् यावत् भक्तिमार्गं न गृह्णाति तावत् सर्वपापप्रतिक्रियाभ्यः 100% शुद्धः न भवितुम् अर्हति। वैदिककर्मणा दाने धन्धान्येन तपसा च क्षणिकरूपेण पापक्रियाविहीनः भवितुमर्हति, परन्तु परक्षणे पुनः पापकर्मणि प्रवृत्तः भवितुमर्हति। यथा यौनजीवने अतिप्रवृत्त्या यौनरोगेण पीडितस्य चिकित्सायां किञ्चित् तीव्रवेदना भवितुमर्हति, ततः सः तावत् पर्यन्तं चिकित्सितः भवति किन्तु हृदयात् लिङ्गकामं दूरीकर्तुं न शक्तवान् इति कारणतः पुनः तस्मिन् एव विषये प्रवृत्तः भूत्वा तस्य रोगस्य शिकारः भवितुमर्हति। अतः चिकित्सा एतादृशस्य यौनरोगस्य दुःखात् अस्थायी निवृत्तिं दातुं शक्नोति, परन्तु यावत् यौनजीवनं गृहीतमिति अवगन्तुं प्रशिक्षितः न भवति तावत् तादृशात् पुनः पुनः दुःखात् उद्धारः कर्तुं न शक्यते। तथा च वेदेषु अनुशंसिताः संस्कारदानतपः क्षणिकरूपेण पापकर्मणि निवारयितुं शक्नुवन्ति,
परन्तु यावत् हृदयं न स्फुटन् भवति तावत् पुनः पुनः पापं कर्तव्यं भविष्यति। श्रीमद्भागवते अन्यत् उदाहरणं सरसि प्रविश्य स्नानं सम्यक् कृत्वा शरीरं सम्यक् करोति तस्य विषये अस्ति। ततः तीरे आगत्य पुनः पृथिव्याः किञ्चित् रजहादाय शरीरस्य उपरि क्षिप्ते। तथा कृष्ण चैतन्य प्रशिक्षितः पुरुषः पापकर्म कामात् सर्वथा मुक्तः भवितुं न शक्नोति। न च ध्यानयोग प्रक्रिया न दार्शनिकानुमान न फलकर्म पाप काम बीजात् तारितुं शक्नुवन्ति। भक्तिर्तेनैव तत्कर्तुं शक्यते। श्रीमद्भागवतस्य चतुर्थी 4.22 39 प्रमाणान्तरम् अस्ति यत्र सनत्कुमारः कथयति यत् मम नृप मनुष्यस्य मिथ्याहङ्कारः तावत् प्रबलायत् तन्बद्धमिव द्रव्यधारयति दृढपाशेन। केवलं भक्ताः वस्य दृढपाशस्य ग्रन्थे अतीव सुलभतया छिन्दितुं शक्नुवन्ति। कृष्णचेतनाया प्रवृत्ताः भवन्ति। अने ये कृष्णचेतनाया न सन्ति किन्तु महान् मीमांसकाः महान् संस्कारकर्तारः वा भवितुं प्रयतन्ते ते भक्तानाम् उन्नतिं कर्तुं न शक्नुवन्ति। अतः मिथ्याहङ्कारस्य कठिनग्रन्थिविमुक्तत्वेन भौतिककर्मप्रवृत्तेः च कृष्णचैतन्यक्रियासु प्रवर्तनं सर्वेषां कर्तव्यमिति। मिथ्याहङ्कारस्य एषः कठिनः ग्रन्थिः अज्ञानात्। यावत् तादात्म्यम् अज्ञानं भवति तावत् सः दुष्कृतं भवति। तेन भौतिकदूषणे उल्झति इति निश्चितम्। तथ्यज्ञानज्ञानमिदं कृष्णचैतन्येन अपि प्रसर्जयितुं शक्यते। यथा पद्मपुराणे यथा कृष्णचैतन्य शुद्ध भक्ति सेवा परमा बोधः। यदा तादृशी बोधः भवति तदा प्रदीप्तवनाग्निः भवति कामनागान् सर्वान् अशुभान् हत्वा। अस्मिन् सन्दर्भे उदाहरणं दीयते यत् यदा वनाग्निः भवति तदा विस्तृतः प्रज्वलनः स्वयमेव वने सर्वान् सर्पान् हन्ति। वने भूमौ बहूना सर्पाः सन्ति। यदा अग्निः भवति तदा सः शुष्कपत्राणि दहति। सर्पाः सदैव क्रान्ताः भवन्ति। ये पशवः चतुष्पादाः सन्ति ते अग्निना पलायनं कर्तुं शक्नुवन्ति अथवा न्यूनातिन्यूनं पलायनस्य प्रयासं कर्तुं शक्नुवन्ति। परन्तु सर्पाः सदैव मारिताः भवन्ति। तथा कृष्णचैतन्यस्य प्रज्वलित्वेन सदैव अज्ञान सर्पाः हन्ति। कृष्णस्य प्रतिज्ञा भौतिकलोके सर्वे चिन्तापूर्णाः सन्ति। सैव द्रव्यसत्त्वस्य स्वभावः क्रमेण समस्याः गच्छन्ति। अतः यदि कोऽपि अस्मान् प्रतिज्ञां करिष्यति यत् मात्रं मयि आश्रितः अहं भवतः सर्वाणि समस्यानि समाधानं करिष्यामि इति वयं कियत् राहतं अनुभवामः। कल्पयतु एव अवश्यं वयं तत् न विश्वसामः। यदि कश्चित् सामान्यः मानवः अस्मान् वदति यत् मा चिन्ता अहं भवतः सर्वकारं गृह्णामि इति वयं तस्य सीमा जानीमः इति कारणेन तस्य तत् कर्तुं शङ्कयामः। परन्तु यदा कृष्णः वदति यत् अहं भवतः कार्यभारं गृह्णामि तदा अस्माभिः तस्य वचने पूर्णविश्वासः भवितव्यः। एतावत् उपशमः च अनुभवितव्यः। कृष्णः सामान्यः पुरुषः सः सर्वशक्तिमान् परमेश्वरः योगेश्वरः सर्वमीमांसक शक्तिनाथः ब्रह्म सैव च। अतः भगवद्गीतायां प्रतिज्ञायते समस्या निराकरण प्रयासान् सर्वान् त्यक्त्वा केवलं मयि समर्पणं कुरु। अहं भवतः कार्यभारं स्वीकृत्य भवतः सर्वान् पापप्रतिक्रियान् निरर्थकान् करिष्यामि इत्यस्माकं सर्वेषां पापक्रियाणां प्रतिक्रियाभ्यः वयं मोचिताः भविष्यामः इति निश्चयः भवितुमर्हति। 2 कृष्ण चैतन्यं सर्वमङ्गलं श्रीरूप गोस्वामिना मङ्गलस्य परिभाषा कृता। स कथ्यते यत् वास्तविकं मङ्गलं जगतः सर्वेषां जनानां कल्याणकार्यम् इत्यर्थः। वर्तमानकाले समाजस्य समुदायस्य राष्ट्रस्य वा दृष्ट्या जनानां समूहाः कल्याणकार्यं कुर्वन्ति। विश्वसहायक्रियायाः कृते संयुक्तराष्ट्रसङ्घरूपेण प्रयासः अपि अस्ति। परन्तु सीमितराष्ट्रीयक्रियाकलापानाम् अभावात् समग्रविश्वस्य कृते एतादृशः सामान्यः जनकल्याणकार्यक्रमः व्यावहारिकरूपेण सम्भवः नास्ति। कृष्णचेतना आन्दोलनं तु एतावत् सुन्दरं यत् सम्पूर्णस्य मानवजातेः सर्वोच्चं लाभं दातुं शक्नोति।
एतेन आन्दोलनेन सर्वे आकृष्टाः भवितुमर्हन्ति, तस्य परिणामे सर्वे अपि अनुभवितुं शक्नुवन्ति। अतः रूप गोस्वामी इत्यादि विद्वांसः सहमताः यत् सम्पूर्णे विश्वे भक्ति सेवायाः कृष्ण चेतना आन्दोलनस्य व्यापकः प्रचार कार्यक्रमः सर्वोच्चः मानवीय कल्याणकारी कार्यः अस्ति। सर्वदुःखस्य अन्तः वयं पापकर्मणा दुःखं प्राप्नुमः पुण्यकर्मणा च रमामः। परन्तु अस्मिन् भौतिके जगति वयं भोक्तुं वा दुःखं प्राप्नुमः वा सामान्यं कारकं दुःखम् एव। मानातु मम अग्रिमे जन्मे अस्मिन् जीवने मम पुण्यकर्मण कारणेन मम सुजन भवति, मम पर्याप्तं धनं, सुशिक्षा, शारीरिक सौन्दर्यं च भवेत्, परन्तु धनिक कुटुम्बे जातः अपि जन्मनः दुःखानि दरिद्रकुटुम्बजनि तस्य बालकस्य समानानि भविष्यन्ति। रसदुःखानि दीनानां धनिना च समाः। तथा च यदा कश्चित् व्याधिः ज्वरः यथा तदा धनिकस्य दरिद्रस्य अपेक्षया न्यूनतया दुःखं न भवति। वेदना तथैव। अतः यावत् भौतिकं अस्तित्वं भवति तावत् एतद् दुःखं भोगं च एकस्मिन् स्तरे एव तिष्ठति, अन्ते दुःखदम्। यदि तु कृष्ण चैतन्यं गृह्णीमः तर्हि कृष्णः श्वास्यति अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि, अहं त्वा सर्वपापेभ्यः सर्वदुःखेभ्यः च मोचयिष्यामीति। तत् वास्तविकं मङ्गलम्। यदा कृष्णः अस्मान् प्रभारं गृह्णाति तदा स क्रमेण अस्मान् अन्तः बहिः च शिक्षयति, येन वयं गृहं पुनः ईश्वरं प्रति गच्छामः। भौतिकदृष्ट्या धनशिक्षा सौन्दर्यस्य उच्चमात्रपितृत्वादिकं प्राप्तं शुभं, किन्तु एतावता दुःखः स्वयः व्यभिचारः भवति। अतः ते वस्तुतः शुभाः न भवन्ति। वास्तविकं मङ्गलं गृहं प्रत्यागन्तुं पुनः ईश्वरं प्रति आनन्दस्य ज्ञानस्य च शाश्वत जीवनस्य कृते तत् श्रीकृष्णस्य शुद्धभक्तिसेवायामेव साध्यं, भौतिकप्रयोजनं विना। अतः शुद्धभक्तिसेवाया प्रवृत्तः सर्वमङ्गलानां आरम्भाय। तदर्थञ्चास्माभिः नियमविधानानुसरणं नित्यं हरिकृष्ण महामन्त्रस्य जपः, भगवतः सेवाया सर्वदा प्रवृत्तः च कर्तव्यः। 3. कृष्ण चैतन्यं परं सुखं जनयति। श्रीलरूपा गोस्वामिना सुखस्य विभिन्नाः स्रोताः विश्लेषिताः। तेन सुखं त्रिधा विभक्तं, यथा 1. भौतिक भोगजन्य सुखम, 2. परम ब्रह्म प्रत्यात् उत्पन्न सुखम, 3. कृष्ण चैतन्यजन्य सुखम। तंत्रशास्त्रे शंकर स्वपत्न्यां सतीमेवं वदति, मम प्रिय भार्या यह गोविन्दचरणकमलेषु आत्मनः समर्पणं कृत्वा एवं शुद्ध कृष्ण चैतन्यं विकसितवान्, सः सर्वेभ्यः सुलभतया पुरस्कृतः भवितुम् अर्हति। वैयक्तिकः इष्टाः सिद्धयः ततः परञ्च शुद्धभक्तः प्राप्तं सुखं भोक्तुं शक्नोति इति। शुद्धभक्तिजन्यं सुखं नित्यत्वात् परमं भवति। यदा तु भौतिकसिद्ध्यात्मात्मानं ब्रह्मत्वबोधात् वा जघन्यं सुखं क्षणिकत्वात् जघन्यं भवति। न हि द्रव्यसुखात् पत्नं निवारणं भवति। अवैयक्तिक ब्रह्मप्रत्यात् उत्पन्नस्य आध्यात्मिक सुखस्य पतनस्य अपि संभावना सर्वा अपि अस्ति। दृष्टं यत् महान् मायावादी सन्न्यासीहातीवुच्च शिक्षिताः प्रायः साक्षात्कृताः च आत्मा न कदाचित् राजनैतिक कार्यं वा समाज कल्याण कार्यं वा कर्तुं शक्नुवन्ति, कारणन्यत् ते वस्तुतः वैयक्तिक बोधे किमपि परमं पारमार्थिकं सुखं न प्राप्नुवन्ति। अतः भौतिक मञ्चं प्रति अवतरित्वा एतादृशेषु लौकिककार्येषु अवश्यं गन्तव्यं। भारते विशेषेण बहवः प्रसङ्गाः सन्ति यत्र एते मायावादी सन्न्यासिनः पुनः भौतिक मञ्चे अवतरन्ति। परन्तु यः व्यक्तिः पूर्णतया कृष्णचेतनाया वर्तते सः कदापि कस्यापि प्रकारस्य भौतिक मञ्चं प्रति नागमिष्यति। यत् अपि आकर्षकाः च स्युः तथापि सः सर्वदा जानाति यत् कृष्णचैतन्यस्य आध्यात्मिकक्रियायाः तुलना कोऽपि भौतिक कल्याणकारः न भवति। अभक्तयोगात् सुखहीनं भवति। यथार्थतः सफलयोगिभिः प्राप्ताः मीमांसकसिद्धयः अष्टसङ्ख्याकाः सन्ति। अनिमा सिद्धिः सामर्थ्येन पाषाणप्रवेशः तेव लघुः भवितुम् अर्हति इति निर्दिश्यते। परन्तु आधुनिक वैज्ञानिक
सुधाराः प्लस्मान् पाषाण प्रवेशं कर्तुं समर्थयन्ति, यतः तेषु एतावता मेट्रोयानानामुत्खननं पर्वतप्रवेशः इत्यादीनां व्यवस्था अस्ति। अतः अणिमा सिद्धि पाषाण प्रवेशस्य प्रयासस्य रहस्यपूर्णसिद्धिः अपि भौतिकविज्ञानेन प्राप्ता अस्ति। तथा योगसिद्धयः सिद्धयः सविकलाः, यथा एकस्मिन् योगसिद्धौ वायुना जले वा प्लवितुं शक्यते इति लघुत्वस्य शक्तिः विकासः भवति, तत् आधुनिकविज्ञानेन अपि प्राप्तम् अस्ति। एतेन अस्मान् वायुना उड्डयमानं जलस्य उपरि प्लवितुं जलस्य अधः यात्रा च कर्तुं शक्यते। अवश्यं मीमांसकसिद्धिवर्गेषु केचन प्रक्रियाः सन्ति येषां विकासं भौतिकवैज्ञानिकाः ज्ञातुं शक्तवन्तः। यथा मीमांसकः योगी सूर्यस्य किरणानाम् उपयोगेन एव सूर्यग्रहं प्रवेष्टुं शक्नोति, एषा सिद्धिः लघुमा उच्यते। तथा योगी अङ्गुल्या चन्द्रं स्पृशति। यद्यपि आधुनिकाः अन्तरिक्षयात्रिकाः अन्तरिक्षयानानां साहाय्येन चन्द्रं गच्छन्ति, तथापि तेषां बहवः कष्टानि भवन्ति। यदा तु योगसिद्धिः हस्तं प्रसारयित्वा अङ्गुल्या चन्द्रं स्पृशितुं शक्नोति, एषा सिद्धिः प्राप्तिरित्यभिधीयते। अनेन प्राप्तिसिद्धिना न केवलं सिद्धः मीमांसकः चन्द्रग्रहं स्पृशति, अपि तु कुत्रापि हस्तं प्रसारयित्वा यत् रोचते तत् ग्रहीतुं शक्नोति। स कस्माच्चित् स्थानात् सहस्रशः माइल् दूरे उपविष्टः स्यात्, यदि रोचते तर्हि तत्रत्याः उद्यानात् फलं ग्रहीतुं शक्नोति इति प्राप्तिसिद्धि। आधुनिकवैज्ञानिकाः परमाणुशस्त्राणि निर्मितवन्तः, येन ते अस्य ग्रहस्य तुच्छं भागं नाशयितुं शक्नुवन्ति, परन्तु इसितानाम्ना प्रसिद्धेन योगसिद्ध्या केवलम् इच्छानुसारं सम्पूर्णं ग्रहं निर्मातुं नाशयितुं च शक्यते। अनया सिद्धिः वशीता इति सिद्ध्या येन कञ्चित् वश्यानेतुं शक्यते, एषः सम्मोहनः प्रायः अप्रतिरोधः। कदाचित् योगी अस्मिन् वसितामीमांसकशक्तौ किञ्चित् सिद्धिः प्राप्तः स्यात्, सः जनानां मध्ये निर्गत्य सर्वविधं व्यर्थं वदति, तेषां मनः नियन्त्र्य शोषणं कृत्वा तेषां धनं हरति, ततः गच्छति इति लभ्यते। प्राकाम्य इति नाम्ना गुह्यसिद्धिः न। तेन प्राकाम्यशक्त्या यत् किमपि रोचते तत् साधयेत्। यथा नेत्रे जलं प्रविश्य पुनः नेत्रान्तरात् बहिः आगन्तुं शक्यते। केवलं स्वेच्छया सह तादृशानि अद्भुतानि कार्याणि कर्तुं शक्नोति। कामवासायिता नाम मीमांसकशक्तेः परा सिद्धिः। एषा अपि माया, परन्तु यत्र प्राकाम्यशक्तिः प्रकृतेः व्याप्तेः अन्तः अद्भुतप्रभावं निर्मातुं कार्यं करोति, तत्र कामवासायिता प्रकृतेः विरोधं कर्तुम् अनुमन्यते। अन्येषु शब्देषु असम्भवं कर्तुम् अवश्यं तादृशानि योगात्मकानि सिद्धानि प्राप्य क्षणिकसुखं महती प्राप्तुं शक्यते। भौतिकसुखं सर्वोत्तम अस्थायी मूर्खतापूर्वकनाधुनिक भौतिक प्रत्ययः स्फुरणं प्रतिमोहिता जनाः कृष्णचेतना आन्दोलनम् अल्पबुद्धिना पुरुषाणां कृते इति चिन्तयन्ति। अहं मम भौतिक सुखानि सुन्दरं अपार्टमेण्टं परिवारं यौन जीवनं च निर्वाहितुं व्यस्तः भवितुं श्रेयस्करम्। एते जनाः न जानन्ति यत् कदापि तेषां भौतिकस्थित्याः बहिः निष्कासनं कर्तुं शक्यते। अज्ञानात् ते न जानन्ति यत् वास्तविकं जीवनं शाश्वतम् अस्ति। शरीरस्य क्षणिकसुखानि जीवनस्य लक्ष्यं न भवन्ति। केवलं कृष्णत्मस्य अज्ञानस्य कारणेन एव जनाः भौतिकसुखानां स्फुरदुन्नतिं प्रतिमोहिताः भवन्ति। अतः श्रीलभक्तिविनोदः उक्तवान् यत् भौतिकज्ञानस्य उन्नतिः मनुष्यस्य मूर्खत्वं करोति, यतः तस्य स्फुरणा तस्य वास्तविकतादात्म्यं विस्मरति। एषः तस्य प्रलयः, यतः तत्मानवीयं जीवनरूपं भौतिकदूषणात् बहिः गन्तुमभिप्रेतम् अस्ति। ध्रुवज्ञानस्य उन्नत्या जनाः अधिकाधिकं भौतिकसत्त्वे संलग्नाः भवन्ति। अस्मात् प्रलयात् तेषां मुक्तेः आशा नास्ति। भौतिकसुखस्वप्ननिराकरणं पतङ्गाः यथा अग्निना आकृष्टाः भवन्ति, तथा वयं संसारस्य स्फुरणेन मोहिताः स्मः। पतङ्गाः प्रविशन्ति महता वेगेन अग्नौ मृताः इति न ज्ञात्वा तेषाम् अग्नौ बलात् प्रवेशः निश्चितं मृत्युः इति अर्थः।
ततएव आधुनिक विज्ञानेन अस्थायी आनन्दाय जीवनस्य केचन तथा स्थिताः आरामाः निर्मिताः, परन्तु तत्सह कालं वयमेतावता भयानकपरिस्थितीना जोखिमं गृह्णामः। यथा श्रीमद्भागवतं पदन्पदन्यद्वित्तमिह लोके पदे पदे आपदावर्ते अस्माकन् असुविधान्यूनीकर्तुं प्रयत्नाः श्रमिकस्य गुरुभारान्वयन् किञ्चित् उपशमनं प्राप्तुं प्रयत्नाः एव सन्ति। यदा सः अतिशयेन असहजः भवति तदा सः भारं शिरः स्कन्धं प्रति स्थापयति, न तु तेन भावान् न कठिनता निवर्ते। ततएव वयमेतावता वैज्ञानिकान् आविष्कारान् उत्पाद्य भौतिकसुखानि प्राप्तुं प्रयत्नशीलाः स्मः, परन्तु ते वस्तुतः सुखं न ददति। वयं केवलं अस्माकं भारस्य स्थितिं परिवर्तयामः। यथा अमेरिकादेशे केवलं स्वमोटरकारेण परिभ्रमणार्थं जनान् एतावत् सङ्कटान् स्वीकुर्वन्तः भवति। ते परिवहनस्य उन्नयनेन स्वसुखं वर्धयितुं प्रयतन्ते, परन्तु ते केवलं भारं परितः स्थापयन्ति। अतः ते अधिकाधिकाः समस्याः सृजन्ति। तेषां एतावन्तः कराः सन्ति यत् तेषाम् अधिकानि मार्गाणि राजमार्गाणि च निर्मातव्यानि, एकस्य उपरि अन्यस्य। अद्यापि ते यातायातस्य जामः, दुर्घटना, प्रदूषणम्, असुविधा च अनुभवन्ति। एषः व्यर्थः प्रयासः अस्ति। वैज्ञानिकाः मन्यन्ते यत् ते जीवनस्य समस्यानां समाधानं कुर्वन्ति, परन्तु जीवनस्य असुविधाः अद्यापि सन्ति। वैज्ञानिकानां च विफलता भवितुमर्हति, यतो हि एषः द्रव्यलोकः स्वभावतः असुविधापूर्णः अस्ति। यथा कृष्णः स्वयं भगवद्गीतायां पुष्टि करोति दुःखालयम् अश्वतन्, तर्हि कथं सुखदं स्थानं कर्तुं शक्नोषि। वयं किमपि भयानकं स्वप्नं पश्यामः, व्याघ्रः सर्पः वा आगच्छति इति, ततः अन्यस्मिन् स्वप्ने परिवर्तनं कर्तुम् इच्छामः। तथा च अस्माकं सुखस्य किञ्चित् कृत्रिम साधनेन निर्माय अस्मिन् द्रव्ये सुखी भवितुं प्रयत्नः केवलं निष्प्रयोजनः स्वप्नः एव। वास्तविकं सुखं कृष्णस्य चरणकमलस्य शरणं भवति। शुद्धभक्तः भक्तिं विना किमपि न इच्छति। हरिभक्तिसुधोदे उपन्यत् प्रह्लाद महाराज भगवतः महान् भक्तः नृसिंहदेवम् अर्धसिंहम् अर्धपुरुषावतारम् यथा प्रार्थितवान् मम प्रियेश्वर, तव पादपद्मं प्रार्थयामि पुनः पुनः। यतः केवलं भक्तिसेवायां बलिष्ठः भवेयम्। अहं केवलं प्रार्थयामि यत् मम कृष्णचेतना अधिकं दृढं स्थिरं च भवतु। यतः कृष्णचेतनायाः भक्तिसेवायाश्च उत्पन्नं सुखम् एतावत् शक्तिशाली यत् तेन सह अन्याः सर्वाः सिद्धयः धर्मः, आर्थिक विकासः, इन्द्रियतृप्ति अपि च प्राप्तिः अपि भवितुम् अर्हति। भौतिकसत्त्वात् मुक्तिः इति। वस्तुतः शुद्धः भक्तः तेषु कस्यापि सिद्धेः आकाङ्क्षा न करोति। यतः कृष्णचैतन्ये भक्तिसेवात् उत्पन्नं सुखम् एतावत् पारमार्थिकम् एतावत् सीमितं च यत् अन्यत् किमपि सुखं तस्य तुलना कर्तुं न शक्नोति। कृष्णचैतन्यस्य सुखस्य एक बिन्दुः अपि अन्यस्मात् कार्यात् उत्पन्नस्य सुखसमुद्रस्य अपेक्षया परं तिष्ठति इति उच्यते। एवं यः कश्चित् शुद्धः भक्तिसेवा अल्पमात्रायाः अपि विकसितः अस्ति, सः धर्मात्, आर्थिक विकासात्, इन्द्रियातृप्त्यात्, मुक्तिभ्यः च उत्पन्नान् अन्यान् सर्वान् सुखान् अतीव सुलभतया बहिः पातुं शक्नोति। खोलावे च श्रीधरेति चैतन्यस्य महान् भक्तः अतीव दरिद्रः आसीत्। सः केलावृक्षाणां पत्रैः निर्मितं चषकं विक्रीय लघुव्यापारं कुर्वन् आसीत्। तस्य आयः प्रायः किमपि नासीत्, तथापि सः स्वस्य अल्पस्य आयस्य 50% गङ्गायाः पूजया व्ययति स्म। अनया 50% सः कथञ्चित् जीवति स्म। चैतन्यः एकदा अस्य गोपनीयस्य भक्तस्य खोलावे च श्रीधरस्य समक्षं प्रकाशनं कृत्वा तस्मै यत् किमपीश्वर्यं रोचते स्म तत् दत्तवान्। श्रीधरस्तु विज्ञापयामास यत् सः किमपीश्वर्यं न इच्छति। सः वर्तमानस्थितौ अत्यन्तं प्रसन्नः आसीत्। केवलं चैतन्यस्य पादकमलस्य प्रति अविचल श्रद्धा भक्ति च प्राप्तुम् इच्छति स्म। तत् शुद्धभक्तानां स्थितिः।
यदि ते 24 घण्टाः प्रतिदिनं भक्तिसेवायां नियोजिताः भवितुमर्हन्ति तर्हि ते अन्यत् किमपि न इच्छन्ति, न मुक्तिसुखमपि परमेन सह एकत्वसेवा। नारद पञ्चरात्रि अपि उत्पन्यते य कश्चित् अल्पापि भक्तिविकसितः सः पिपली धर्मात् आर्थिक विकासात् इन्द्रियातृत्यात् पञ्चविधमोक्षात् वा किमपि प्रकारस्य सुखस्य चिन्ता न करोति। धर्मात् आर्थिक विकासात् मोक्षात् इन्द्रियातृत्यात् वायत् किमपि प्रकारस्य सुखं शुद्धभक्तस्य हृदये प्रवेशं कर्तुमपि न साहसं कर्तुं शक्नोति। उपपन्यत्यथा राज्ञा व्यक्तित्वप्रजराः दास्यः च राज्ञी मातृपूर्वकं नमस्कृत्य अनुसरन्ति तथा धर्मस्य आर्थिक विकासस्य इन्द्रियतृप्तेः मोक्षस्य चानन्दाः भगवतः भक्तिसेवाम् अनुवर्तन्ते। अर्थात शुद्ध भक्तस्य कस्यापि स्रोतः उत्पन्नस्य किमपि प्रकारस्य सुखस्य अभावः नास्ति। स कृष्णसेवामात्रं न इच्छति परन्तु अनैकामः भवितुम् अर्हति चेति भगवान् भक्तस्य याचना विना तत्पूरयति। 4. शुद्ध भक्ति सेवाया दुर्लभता आध्यात्मिक जीवनस्य प्रारंभिकपदे तपे तत्सदृशाः प्रक्रियाः चात्मसाक्षात्कार प्राप्त्यर्थं भवन्ति, परन्तु एतेषां प्रक्रियाणां निष्पादकः भौतिककामनाहीनः अपि भक्तिसेवां प्राप्तुं न शक्नोति। तथा च भक्तिसेवां प्राप्त्यर्थं स्वयमेव आकाङ्क्षा अपि न बहुआशाजनकपरिणतः कृष्णाय केवलं कस्यचित् कृते भक्तिसेवा प्रदानं कर्तुं न सहमतः। कृष्णाय सहजतया मनुष्याय भौतिक सुखं वा मुक्तिं वा दातुं शक्नोति, परन्तु सः स्वभक्तिसेवाया व्यक्तिं प्रदातुं बहु सुलभतया न सहमतः। भक्तिसेवा वस्तुतः शुद्धभक्तस्य दयायाः माध्यमेन एव प्राप्तुं शक्यते। चैतन्य चरितामृते मध्य 19.151 उक्तम् गुरु शिष्य भक्तस्य कृपया कृष्णस्य च दयाया कृते भक्तिमञ्चं साधितुं शक्यते, अनयोपायः नास्ति इति। भक्तिविलम्बता तन्त्रशास्त्रे अपि पुष्टा, यत्र शङ्करः सति माहमं सति। यदि कश्चित् अति सूक्ष्मः दार्शनिकः ज्ञानविधि विश्लेष्य तर्हि सः भौतिक संलग्नतायाः मुक्तिं प्राप्तुं शक्नोति। वेदेषु अनुशंसितानां विधिज्ञानाम् अनुष्ठानेन पुण्यमञ्चे उन्नतिं कर्तुं शक्यते, तेन पूर्णतया जीवनस्य सौभाग्यं भोक्तुं शक्यते। परन्तु एतादृशाः सर्वेऽपि प्रयासाः कदापि भगवतः भक्तिसेवां कर्तुं न शक्नुवन्ति, न तु अनेकानि जन्मसहस्राणि तादृश्यः प्रक्रियाभिः तदर्थं प्रयतन्ते अपेति। श्रीमद्भागवते प्रह्लादे महाराजः पुष्टते यत् केवलं व्यक्तित्वप्रयत्नेन वा उच्चाधिकारिणा निर्देशेन वा भक्तिपदवीं प्राप्तुं न शक्यते। विशुद्धस्य भक्तस्य पादकमले रजसाधनः भवितुमर्हति, यः पूर्णतया कामदूषणात् विमुक्तः अस्ति। भक्तिं दुस्वादनं भक्तिसेवा कृष्णस्य तस्य भक्तानां च दयायाः श्रिता अस्ति। यावत् वयं शुद्धभक्तस्य चरणकमलेषु न समर्पयामः तावत् शुद्धभक्तिसेवामञ्चे आगन्तुं न शक्यते। स्वप्रयत्नेन भृङ्गेन पुटस्य अन्तः मधुस्वादु कर्तुं न शक्नोति। पुटं श्रेष्ठेन अवश्यमेव उद्घाटितव्यम्। यदि भृङ्गेन केवलं पुटस्य बहिः लेह्यति, अधुनाहं मधुस्वाद्यामि इति चिन्तयति, तर्हि सः भ्रमे अस्ति। तथा च यावत् भक्तेन द्वारं न उद्घाट्यते तावत् कोऽपि भक्तिसेवायां प्रवेशं कर्तुं न शक्नोति। अतः रूप गोस्वामी आदौ गुर्वाश्रयं भक्तिसिद्धान्तानुवर्तमान् शिष्यानुक्रमात् गुरुं स्वीकुर्वन् भक्तिसेवायां प्रथमं सोपानं तदा त्वं भक्तिमार्गे अतिसुलभतया प्रविशसि। भवद्भिः गुरुचिन्वितव्यं यः निष्किञ्चनः विहीनः कामः पादकमलं स्वीकृतं सर्वकामैः समाप्तम्। एतादृशः शुद्धः भक्तः केवलं भगवतः सेवायां प्रवृत्तः भवितुम् इच्छति यत् सः यस्मिन् कस्मिन् अपि दशायां वर्ते। राजा युधिष्ठिरः तादृशः शुद्धः भक्तः आसीत्। श्रीमद्भागवतस्य पंचमे 5.6-18 नारदः युधिष्ठिरमाह मम नृप श्रीकृष्ण इव मुकुंद इति प्रसिद्धः पाण्डवानां यदुना च शाश्वतः रक्षकः स च भक्तः गुरुः।
उपदेशः च सर्वथा अस्ति। स एव भक्तः कृते मात्रः पूजयीश्वरः अस्ति। सः अतीव प्रियः स्निग्धः च अस्ति। सः भक्तः सर्वेषां क्रियाकलापानां व्यक्तिगत पारिवारिकानां निर्देशकः अस्ति। किंच स कदाचित् भक्तः आदेशान् भक्तः दूतः विनिर्वहति। भगवता दत्तानि सर्वाणि अनुग्रहाणि परेषां कृते स्वप्ने न स्युः। श्लोकस्य अभिप्रायः अस्ति यत् भगवान् सहजतया मोक्षं ददाति किन्तु सः दुर्लभतया आत्मा भक्तिसेवां मङ्गलीकुर्वति। यतः भक्तिसेवया भगवान् स्वयं भक्तेन कृतः भवति। 5 भक्तिः परमेन सह एकत्वस्य सुखं न्यूनीकरोति। श्रीलरूप गोस्वामिः कथयति यत् ब्रह्मानन्दः परमेकत्वस्य वा सुखं कोटिगुणं चेत् तत्पि भक्तिसागरजन्यसुखस्य परमाणुखण्डेन सह तुलना कर्तुं न शक्यते। हरिभक्ति सुधोधे प्रह्लादे महाराज नृसिंहदेवं स्तोत्रः तर्पयन् आह प्रिय जगदीश्वर तव सन्निधौ पारमार्थिकं सुखं अनुभवामि। सुख सागरे विलीनः भवम्। अस्य आनन्दसागरापेक्षया भूमौ गोखोरेण त्यक्तस्य आभासस्य जलात् अधिकं ब्रह्मानन्दस्य सुखं मने इति। तथा च भावार्थदीपिकायां श्रीधरस्वामिनः भाष्ये श्रीमद्भागवतभाष्ये प्रभो केचित् भगवद्भक्तिमृताब्दे तरन्ते ये च सुधामृतं रमन्ते नैरेशनव्योर पास्ट टाइम्स अवश्यं ज्ञातव्यमानन्दं ये सदै धर्मात् आर्थिक विकासात् इंद्रियातिरिक्त्यात् मुक्तिभ्यः च उत्पन्नस्य सुखस्य मूल्यं न्यूनीकरोति। एतादृशः पारमार्थिकः भक्तः भक्तिव्यतिरिक्तं किमपि सुखं विद्धि तृणात् श्रेष्ठं न मन्यते इति। 6 केवलं भक्तिः कृष्ण अनाकर्षितुं शक्नोति। श्रीलरूप गोस्वामिना उपन्यत भक्तिसेवा कृष्णमपि आकर्षयति। कृष्णः सर्वान् आकर्षयति परंतु भक्ति सेवा कृष्ण अनाकर्षयति। परमाया भक्ति प्रतीकं राधाराणी कृष्णः मदन मोहनः इति कथ्यते। यत् सः तावत् आकर्षकः अस्ति यत् सः कामदेव सहस्राणाम् आकर्षणं पराजितुं शक्नोति। राधाराणी तु अद्यापि आकर्षकत्वेन हि सा कृष्णमपि आकर्षयितुं शक्नोति। अतः भक्ताः तस्याः मदन मोहन मोहिनीं कामदेव आकर्षकमिति वदन्ति। मदन इत्यर्थः लिंगाकर्षणम्। अतः कृष्णस्य मदन मोहनत्वात् कृष्णाकर्षणं चेत् लिंगाकर्षणस्य अपि उपेक्षा कर्तुं शक्यते। अस्मिन् भौतिकलोके यौन सम्बन्धः सर्वान् आकर्षयति। ननु सर्वं द्रव्यं मैथुनेन धावति तथा स्थितं सुखं मैथुनात् आरभ्यते। सामान्यतया पुरुषः स्वस्य यौनकामस्य तृतीयार्थं विवाहं करोति। 3 प्रकारेण सः सन्तानं जनयति। यदा बालकाः प्रौढाः भवन्ति तदा विवाहं कृत्वा अधिकाः सन्तानाः भवन्ति। सर्वं एकस्यैव प्रयोजनाय भवति। लिङ्गं भौतिकसुखस्य अर्थः श्री सुन्दरी ऐश्वर्य धनं प्रजा सन्तति इति त्रयः। सामान्यतया जनाः उत्तमं भार्यां उत्तमं बैंकशेषम् उत्तमं परिवारं च इच्छन्ति। यदि पुरुषस्य एतानि वस्तूनि सन्ति तर्हि सः सफलः इति मन्यते। भार्या सन्तान मित्र धन प्राप्तये निर्वाहाय च प्रयत्नेन अस्य भौतिकलोकस्य आकर्षणं कठिनतरं च भवति। अस्माकं जगतः स्फुरणेन आकृष्टाः परिहृताः कृष्णाभिकृष्टाः भवितुं प्रयत्नशीलाः भवेयुः। अस्मिन् सन्दर्भे श्रीयामुनाचार्य उवाच कृष्णस्य सौन्दर्येन आकृष्टः तस्य चरणकमलस्य विद्वारब्धः इति कारणतः नृत्यं नूतनं रसं अनुभवामि। अतः मैथुनं चिन्तयमानं मात्रेण मम मधुरं विरक्ततया कुञ्चितं भवति। अहं थूकितुमिच्छामीति। कृष्णेनाकृष्टे कामदेवः पराजितः भूत्वा जगत् जयति। अन्यथा द्रव्यलोकं सुदुष्करम्। परन्तु यदि कश्चित् कृष्णस्य पादपद्मं बहुबलतया गृह्णाति कृष्ण अन्त्राहि मा कृष्णाय प्रतिज्ञायते अहं त्वा तारिष्यामि चिन्ता मा कुरु इति। भगवद्गीतायां कृष्णः अर्जुनाय कथयति यत् त्वं जगति वक्तुं शक्नोषि अहं मम शुद्धं भक्तं रक्षिष्यामीति।
कृष्णपाद कमलमाश्रिते एवं मानव जीवनस्य लक्ष्यन्यत् भौतिकलोकस्य गृहीणात् निर्गन्तुं भवति तदेव तेषां व्यापारः इति जनाः न जानन्ति। अनेकोऽपि व्यापारः वयम् अस्मिन् भौतिकजगति उलझन्तः स्मः इति अर्थः। श्रीमती राधाराणी भक्तिरागी भक्तिं कर्तुं राधारण्यस्य पदानुसरणं भवति। वृन्दावने भक्ताः स्वभक्तिसेवायां सिद्ध्यर्थं स्वं राधाराणी संस्थापयन्ति। अनेषु शब्देषु भक्तिसेवा भौतिकजगत्क्रिया न भवति, साक्षात् राधाराणी भवति। भगवद्गीतायां महात्मा वा दैवी प्रकृतिः आन्तरिकूर्जा राधारणी रक्षणे सन्ति इति पुष्टिः अस्ति। अतः साक्षात् कृष्णस्य आन्तरिकशक्तिं कृत्वा भक्तिसेवा कृष्णमपि आकर्षयति। एतत् तथ्यं श्रीमद्भागवतस्य 11.11.20 श्रीकृष्णेन समर्थितं, यत्र स कथयति यत् मम प्रिय उद्धव, मम भक्तानां कृते भक्तिसेवाया यत् आकर्षणं मम अनुभूयते तत् न करणम् इति मम प्रिय उद्धव मत्तः ज्ञातव्यं योगेन दार्शनिकानुमानेन संस्कारज्ञेन वेदान्तस्य अध्ययनेन तीव्रतपसाभ्यासेन दाने सर्वदानेन वा अपि प्राप्यते। एतानि अवश्यानि सुमनोहराणि कार्याणि नेतुं मम भक्तः कृतं परमं प्रेम्णा सेवा आकर्षकाः इति। कृष्णाय कथयन् स्वभक्तानां भक्तिसेवायाम् आकृष्टाः भवति इति श्रीमद्भागवतस्य 7मे 7.10-48 ग्रन्थे नारदमुनिः वर्णितः। तत्र नारदः राजानं युधिष्ठिरं वदति, यदा राजा प्रह्लाद महाराजस्य चरित्रस्य वैभवं प्रशंसति, भक्तः परभक्तानां कार्याणि सर्वदा प्रशंसति। युधिष्ठिरः प्रह्लादस्य गुणान् प्रशंसनासीत्। तत् प्रशंसनं शुद्धभक्तस्य एकं लक्षणम्। शुद्धः भक्तः कदापि आत्मानं महत् न मन्यते, सः सर्वदा मन्यते यत् अन्ये भक्ताः स्वतः अधिकाः सन्ति। प्रह्लाद महाराज तत्त्वतः भगवतः भक्तः अहं तु किमपि नास्मि इति चिन्तयन् नारदेनोक्तः मम प्रिय राजा युधिष्ठिर, त्वमेव पाण्डुभ्रातरः भाग्यवन्तः अस्मिन् जगति जनाः। अस्मिन् ग्रहे प्रादुर्भूतः परमात्मानं भवद्भ्यः साधारणं मानवत्वेन उपस्थापयति। सः भवद्भ्यः सह सर्वदा सर्वेषु परिस्थितिषु वर्ते। त्वया सह वसति परनेत्राभ्याम् आच्छाद्यते। अनेन अवगन्तुं शक्नुवन्ति यत् सः परमेश्वरः अस्ति, किन्तु सः भवता सह यद्यपि भवतः मातुलत्वेन, भवतः मित्रत्वेन, भवतः दूतत्वेन अपि वसति। अतः भवता ज्ञातव्यं यत् त्वत्तोऽधिकं भाग्यं लोके न कश्चित् इति। भगवद्गीतायां कृष्णस्य सार्वत्रिकरूपेण प्रादुर्भूते अर्जुनाय प्रार्थितवान्, कृष्ण मया त्वं मम मातुलभ्राता इति चिन्तितम्, अतः मया त्वं कृष्णम् इति वा कथयन् एतावता प्रकारेण अनादरः कृतः मित्रत्वं तु एतावत् महत् यत् अहम् अवगन्तुं न शक्तवान्। सु पाण्डवानां स्थितिः आसीत्। यद्यपि कृष्णः सर्वमहात्मानां श्रेष्ठतमः भगवान्, तथापि तेषां राजभ्रातृभ्यः सह तेषां भक्त्या, तेषां मैत्र्याः, तेषां प्रेम्णा च आकृष्टः सन् एव स्थितवान्। तदेव प्रमाणं भक्तिक्रियायाः महती एषा। भगवन्तमपि आकर्षयितुं शक्नोति। ईश्वरः महान् अस्ति, परन्तु भक्तिसेवा ईश्वरापेक्षया अधिका अस्ति, यतः सा तन् आकर्षयति। भगवतः सेवायां किं महत् मूल्यं वर्तते इति कदापि न अवगन्तुं शक्नुवन्ति ये जनाः भक्तिसेवायां न सन्ति।